नमस्ते ललितादेवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टते मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तुते। सुताघटे सुश्रिक्तान्ये शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणि ऐश्वर्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामि नमोऽस्तुते। राजीवलोचने पूर्णा पूर्णचन्द्रविधायिनी सौभाग्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। गणेशस्कन्दजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामि नमोऽस्तुते। सुवासनी प्रिये मातः सौमङ्गल्या विवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामि नमोऽस्तुते। मार्कण्डेय महाभक्ता सुब्रह्मण्यसुपूजिते श्रीराजराजेश्वरीथम् अभिरामि नमोऽस्तुते। सान्निध्यं कुरु कल्याणी मम पूजा गृहे शुभा बिम्बे दीपे तदा पुष्पे हरिद्रा कुङ्कुमा मम